रामचन्द्रः पारिजातः समस्त कल्याण गुणभिरामः सीतामुखाम्बोरुः चञ्चरिकः निरन्तरं मङ्गलामातनोतु। श्रीरामचन्द्रः पारिजातः समस्त कल्याण गुणभिरामः सीतामुखाम्बोरुः चञ्चरिकः निरन्तरं मङ्गलामातनोतु। श्रीरामचन्द्रः पारिजातः समस्त कल्याण गुणभिरामः सीतामुखाम्बोरुः चञ्चरिकः निरन्तरं मङ्गलामातनोतु। श्रीरामचन्द्रः पारिजातः समस्त कल्याण गुणभिरामः सीतामुखाम्बोरुः चञ्चरिकः निरन्तरं मङ्गलामातनोतु। श्रीरामचन्द्रः पारिजातः समस्त कल्याण गुणभिरामः सीतामुखाम्बोरुः चञ्चरिकः निरन्तरं मङ्गलामातनोतु। श्रीरामचन्द्रः पारिजातः समस्त कल्याण गुणभिरामः सीतामुखाम्बोरुः चञ्चरिकः निरन्तरं मङ्गलामातनोतु। श्रीरामचन्द्रः पारिजातः समस्त कल्याण गुणभिरामः सीतामुखाम्बोरुः चञ्चरिकः निरन्तरं मङ्गलामातनोतु। श्रीरामचन्द्रः पारिजातः समस्त कल्याण गुणभिरामः सीतामुखाम्बोरुः चञ्चरिकः निरन्तरं मङ्गलामातनोतु। श्रीरामचन्द्रः पारिजातः समस्त कल्याण गुणभिरामः सीतामुखाम्बोरुः चञ्चरिकः निरन्तरं मङ्गलामातनो